मंत्र खत्म होने से पहले आपका दुश्मन चलना भूल जाएगा, क्योंकि पापी शत्रुओं को रुलाने वाले रुद्र रूपी भगवान शिव शंभू का यह बहुत ही उग्र मंत्र है। भक्तों, इस मंत्र का नित्य दिन जाप करने वाले या उच्चारण पाठ को श्रवण करने वाले व्यक्ति के जीवन से सभी प्रकार के दुष्ट शत्रु हमेशा दूर रहते हैं। भूत पिशाच जैसे नकारात्मक शक्ति और मानव रूपी शत्रुओं का नाश होना तय माना गया है। भक्तों, अगर आप भी अपने जीवन को शत्रु से मुक्त रखना चाहते हैं तो जब भी मौका मिले भगवान शिव जी का ध्यान करते हुए जीवन से शत्रुओं को दूर रखने और सभी सुखों से परिपूर्ण रखने की विनती भगवान शिव जी से करते हुए नियम के अनुसार इस मंत्र का एक माला जाप या मंत्र संख्या के अनुसार मंत्र उच्चारण पाठ पूरा 108 बार जरूर सुने। महारुद्र शिव जी के इस मंत्र के प्रभाव से आपका शत्रु अपने कर्मों का फल तुरंत भुगत लेगा। भक्तों, और आपके जीवन से सभी बाधाएं स्वतः समाप्त होकर सुखों की प्राप्ति होने लगेगी। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये, ॐ नमो भूताधिपतये, ॐ नमो रुद्राय। लल खड्ग रावण विहर विहर सरसर नृत्य नृत्य अस्मशान भस्मांचित शरीराय घंटा कपाल माला धराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सर सर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिदाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड़ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपते रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। ॐ नमः पशुपतये ॐ नमो भूताधिपतये ॐ नमो रुद्राय ललखड्ग रावण विहर विहर सरसर नृत्य नृत्य श्मशान भस्मांचित शरीराय घंटा कपाल मालाधराय व्याघ्र चर्म परिधानाय सासांग कृत शेखराय कृष्ण सर्प यज्ञोपवीतिने चल चल वल्ग वल्ग अनिवर्ति कपालिने हन हन भूतान त्रासय त्रासय मंडल मध्ये घट्ट घट्ट रुद्रांकुशेन समयं परवेशय परवेशय आवेशय आवेशय चंडासिधाराधिपति रुद्र आज्ञापयति स्वाहा। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य के साथ सही कर्म करते हुए भगवान शिव पर भरोसा रखें।